शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमम् शिवमार्गप्रणेतारम् प्रणदोऽस्मि सदा शिवम् वळवपुषमिन्धोर्मण्डले सन्निविष्टम् भुजगवलयहारम् भस्मदिग्दाङ्गमीशम् हरिणपरशुपाणि चारुचन्द्रार्धमौली हृदयकमलमध्ये सन्ततं चिन्तयामि ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कवर्धिने नमः ॐ मे लोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ कट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिबिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ सिद्धिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामारये नमः ॐ अन्तकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जडाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः ॐ भस्मोधूलिदविग्रहाय नमः ॐ सा प्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रयी नमः ॐ मनीश्वरा नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ निजमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक् य नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापदये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्दर्शाय नमः ॐ गिरीशाय नमः ॐ गिरिशाय नमः खाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिदद्विने नमः ॐ गिरिप्रियाय नमः ॐ ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमदाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक् क्रमाय नमः ॐ रुद्राय नमः ॐ भूतपदये नमः ॐ स्थाणवे नमः ॐ महिर्बुज्ञाय नमः ॐ दिगम्बराय नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ण्डपरशवे नमः ॐ मजाय नमः ॐ पाशविमोचकाय नमः ॐ मृढाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पुषदन्तभिदे नमः ॐ ग्राय नमः ॐ दक्षाध्वरहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः सहस्राक्षाय नमः ॐ सहस्रपते नमः ॐ अवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारका राये ओ करचरणकृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व शिव शिवकरुणाब्धे श्रीमहादेव शम्भो